ओम हलीं धकर्णागायै नमः स्वाहा ओम हलीं घोरशब्दप्रबोधन्यै नमः स्वाहा ओम हलीं धामन्यै नमः ओम हलीं दामन्प्रीत्यायै नमः ओम हलीं भगतन्द्रप्रकाशिन्यै नमः ओम हलीं अनेकरूपिण्यै नमः ओम हलीं अम्बायै नमः ओम हलीं अणिमासिद्धिदायिन्यै नमः ओम हलीं आमन्त्रिण्यै नमः ओम हलीं अनुत्तरै नमः ओम हलीं अनुमदभानुसंस्कृतायै नमः ओम हलीं तारायै नमः ओम हलीं तन्दत्भक्त्यै नमः ओम हलीं तन्त्रायै नमः ओम हलीं तत्त्वरूपायै नमः ओम हलीं तपस्विन्यै नमः ओम हलीं तरङ्गिन्यै